तं स्मरं तं यस्याश्रयणेन भूरि मनुजा यत्नं विना प्राजयन् तस्मै श्रीहरये सुपुष्टिकरणं सारं तरूणामिदं सर्वेषां महसां विवर्धनमिदं स्नानं स्नातुं च मत्वार्पये। सांस श्रीकृष्ण भगवते नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं कारयित्वा चन्दनतुलसीपत्रं समर्पयामि। बोलो हरे कृष्ण महाराज की जय। ततः शर्करा स्नानं भक्त्यांग प्रभव प्रसन्न वदना कारुण्यवार्धि हरे साधु ब्राह्मण देव रंजन करो नारायण श्रीपते। इक्षो सारत एव सृष्टुहिता रम्यमलापक्षयां स्नातुं त्वं सितशर्करा मधमया विद्यार्पितां स्वीकुरु। सांस श्री कृष्ण भगवते नमः। शर्करा स्नानं समर्पयामि। बोलो स्वामी नारायण भगवान की जय। शर्करा स्नानान्ते शुद्धोदक स्नानं कारयित्वा चन्दन तुलसीपत्रं समर्पयामि। ततः सुगन्धि तैलं समर्पयामि। કેસરવાળું પાણી પણ ભીખાભાઈ આપી દીધું. હવે ભક્તજનો મહારાજનો અભિષેક શરૂ થાય છે, બધાએ દર્શન કરતા આવજો। हे धर्मपुत्र हरि कृष्ण तप प्रियाद्य नारायणाखिल गुरो विजितेन्द्रियेश ज्ञानेन्द्र गोकुलसुते सहरे रजन्मन् कृष्णं नमामि सततं यवतारिणं त्वां बृहत्प्रतधरात्मज वासुदेव भक्त्यात्मजास्तिकमः व्रतसाधुशील स्वामी स्वतन्त्रघनने ततनीलकण्ठ कृष्णं नमामि सततं यवतारिणान्तं। स्वामिनारायण भगवान की जय। योगेश्वराति करुणाद्रविलोकनाब्जं सिद्धेश्वरो त्वमताब्द विकास सूर्य पाखण्डखण्डनपटो स्वजनार्तजीतं कृष्णं नमामि सततं यवतारिणां त्वं ब्रह्मन् परात्पर विभोक्षरवास विष्णो कारुण्यसागर महामुनिवन्दिताग्रे भक्तप्रियोत्तमसुराधिपवन्द्यपाद कृष्णं नमामि सततं यवतारिणां त्वं। श्रीनारायण लक्ष्मीपते जनपते स्वपते परात्मन् मायापते मुनिपते जपते महात्मन् गोपीपते क्षरपते व्यतात्मन् कृष्णं नमामि सततं यवतारिणं त्वं। शुद्ध प्रकल्प पुरुषोत्तम मोक्षदाय दान्ताति शान्ति विशदाशय भक्तिलभ्य वाग्मी क्षमादरणिते शुभलक्ष्मपाद कृष्णं नमामि सततं यवतारिणं त्वं गोपीनाथ श्री महाराज की जय। श्री राधा कृष्ण देव की जय। सर्वोपकार परात्पर पूर्ण कीर्ति निर्दोष निष्पृह विसन्नित भक्त पूज्य लोभादिदोषदमनाचित कौलं कृष्णं नमामि सततं यवतारिणां त्वं यज्ञेयज्ञहृदयामरयज्ञप्रार्तो यज्ञेशयज्ञफलकोत्तमयज्ञकर्त यज्ञेयज्ञविधिसंसनयज्ञमूर्ते कृष्णं नमामि सततं यवतारिणां त्वं स्वामिनारायण भगवान की जय। श्री बाल स्वरूप घनश्याम महाराज की जय। सर्वज्ञ दिव्य मनोज्ञ सत्यं वेदैक वेद पुरुषार्थ दीनबन्धो धर्मेष्ट निर्गुण निरञ्जन नित्यमोक्त कृष्णं नमामि सततं यवतारिणं त्वं गोविन्द केशव वरेण्य महातिराज दैत्यान्तकामहसुभासुतवर्णिवेश स्वस्तोत्र पाठक जनैच्छित सर्वदायि कृष्णं नमामि सततं यवतारिणां त्वं कृष्णं नमामि सततं यवतारिणां त्वं। हरे कृष्ण महाराज की जय। श्री स्वामिनारायण भगवान की जय। हरि ओम। सहस्रश्रीरेखा पुरुषः सहस्राक्षः सहस्रपादः सभूमिगुं सर्वतः श्रुत्वा व्यतिष्ठदशाङ्गुलं मा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा भूतामृतत्वस्येष्यानो यदन्नेन तिरोहति। स्वामिनारायण भगवान की जय। बाल स्वरूप घनश्याम महाराज की जय। एतावानस्य महिमा सोऽव्ययाश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैतपुरुषः पादोऽस्येह भवत पुनः ततो।